प्रिय भक्तों, आषाढ़ गुप्त नवरात्रि में माँ कात्यायनी के बाद सातवें दिन देवी कालरात्रि की पूजा, स्तोत्र और कवच का पाठ करने से भय, भूत, प्रेत और नकारात्मक ऊर्जाओं का नाश होता है। अतः आइए बड़े ही श्रद्धापूर्वक हम सभी माँ कालरात्रि के स्तोत्र और कवच का पाठ करते हैं। ॐ देवी कालरात्र्यै नमः। एकवेणी जपाकर्ण पूरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनामूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्माला विभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोद्वाघः पार्णिकां मम महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान्नसरोरुहाम्। एवं सञ्चिन्तयेत्काल रात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कामदीशकुपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पूरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनामूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्माला विभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोद्वाघः पार्णिकां मम महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान्नसरोरुहाम्। एवं सञ्चिन्तयेत्काल रात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कामदीशकुपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पूरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनामूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोद्वाघः पार्णिकां मम महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान्नसरोरुहाम्। एवं सञ्चिन्तयेत्काल रात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कामदीशकुपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी। कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पूरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनामूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालिं दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोद्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान्नसरोरुहाम्। एवं सञ्चिन्तयेत्काल रात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कामदीशकुपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु दुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पूरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनामूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालिं दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोद्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां। पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान्नसरोरुहाम्। एवं सञ्चिन्तयेत्काल रात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कामदीशकुपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पूरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनामूर्धध्वजाकृष्टा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोध्वाघः पार्णिकां मम महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान्नसरोरुहाम्। एवं सञ्चिन्तयेत्काल रात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कामदीशकुपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु दुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एक वेणी जपा कर्ण पूरा नग्ना खरा स्थिता। लंबोष्ठी कर्णिका करणी तैलाभ्यक्त शरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धनामूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्माला विभूषितां। दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोद्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा। घोरदंशकरालास्यां पीनोन्नतपयोधरां। सुखप्रसन्नवदना स्मेरान्नसरोरुहाम्। एवं सञ्चिन्तयेत्काल रात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदीशकुपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि। ललाटे सततं पातु दुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम। कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि। तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपा कर्ण पूरा नग्ना खरा स्थिता। लंबोष्ठी कर्णिका करणी तैलाभ्यक्त शरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धनामूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्माला विभूषितां। दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोद्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा। घोरदंशकरालास्यां पीनोन्नतपयोधरां। सुखप्रसन्नवदना स्मेरान्नसरोरुहाम्। एवं सञ्चिन्तयेत्काल रात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदीशकुपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि। ललाटे सततं पातु दुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम। कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि। तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पूरा नग्ना खरा स्थिता। लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धनामूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां। कालरात्रिं करालिं का दिव्यां विद्युन्मालाविभूषितां। दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजां। अभयं वरदां चैव दक्षिणोद्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा। घोरदंशकरालास्यां पीनोन्नतपयोधरां। सुखप्रसन्नवदना स्मेरान्नसरोरुहां। एवं सञ्चिन्तयेत्काल रात्रिं सर्वकामसमृद्धिदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पघ्नी कामदीशकुपान्विता। कामबीजजपानन्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि। ललाटे सततं पातु दुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम। कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि। तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पूरा नग्ना खरा स्थिता। लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनामूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोद्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान्नसरोरुहाम्। एवं सञ्चिन्तयेत्काल रात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कामदीशकुपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु दुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पूरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिका कर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनामूर्ध्वध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवदनां घोरां मुक्तकेशीं चतुर्भुजां कालरात्रिं करालिं का दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोद्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान्नसरोरुहाम्। एवं सञ्चिन्तयेत्काल रात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पघ्नी कामदीशकुपान्विता कामबीजजपानन्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ती नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु दुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। इति श्रीदेवी कालरात्रि स्तोत्रम् एवं कवचं सम्पूर्णम्।